दामोदरस्तोत्रं पठिस्तुवा बालसुब्रह्मण्यं कलवलपल्ली अग्रे कुरूणाम् अथ पाण्डवानां दुःशासनेनाहृतवस्त्रकेशं कृष्णा तदाक्रोशदनन्यनाथ गोविन्द दामोदर माधवेति श्रीकृष्णविष्णो मधुकैटभारे भक्तानुकम्पिन् भगवन्मुरारे त्रायस्व मां केशव लोकनाथ गोविन्द दामोदर मातवेति विक्रेतुकामा किल गोपकन्या मुरारिपादार्पितचित्तवृत्तिः दध्यादिकं मोहवसाधवोचत् गोविन्द दमोदरमाधवेति उलूखले च सङ्घटयन्त्यो मुसलैः प्रमुग्धाः गायन्ति गोप्यो जनितानुरागा गोविन्ददमोदर माधवेति काचित् कराम्भोजपुटे निषण्णं क्रीडासुकं किं सुखरक्ततुण्डम् अध्यापयामास सरोरुहाक्षी गोविन्ददमोदर माधवेति गृहे गृहे गोपवतु समूहः प्रतिक्षणं सारिकाणां स्खलद्गिरां वाचयितुं प्रवृत्तो गोविन्द दामोदर माधवे पर्यङ्किकाफाजमलं कुमारं गोपकन्याः जगुः प्रबन्धं स्वरताडबन्धं गोविन्द दामोदरमाधवेति रामानुजं ईक्षणकेळिलोलम् गोपी गृहीत्वा नवनीतगोलं आबालकं बालकं बालकमाजुहाव गोविन्द दामोदर माधयेति विचित्रवर्णाभर्णाभिरामे अभिधेहि वक्त्राम्बुजराचहंसि सदा मदीये रसनेग्ररङ्गे गोविन्ददामोदर माधवेति अङ्काधिरूढं शिशुगोपगूढं स्तनं धयन्तं कमलैककान्तम् सम्बोधयामा समुदाय सोदा माधवेति क्रीडन्तं नन्तर् स्वं समं वयस्यैः पशुपालबालैः प्रेम्णाय सोदा कृष्णं गोविन्द दामोदर माधवेति यशोदयागाढं उलूखलेन गोकण्ठपाशेन निबध्यमानः रुरोदमन्दं नवनीतभोजी गोविन्द दामोदर माधवेति ङ्कणे कङ्कणकेल्लिलोलम् गोपी गृहीत्वा नवनीतगोलम् आमर्तयत्पाणितलेन नेत्रे गोविन्द दामोदर माधवेति गृहे गृहे गोपवधू कदम्बाः सर्वे मिलित्वा समवायुयोगे पुण्यानि नामानि पठन्ति नित्यं गोविन्ददमोदर माधवेति मन्दारमूले वदना विरामं बिम्बाधरे पूरितवेणुनादम् गो गोपी गो गोपगोपीजनमध्यसंस्थं गोविन्द दामोदर माधवेति गोविन्द दामोदर माधवे